ददातु। विश्वे देवासयमागेन्तामां प्रतिष्ठा अपान्तक वरुणाय नमः। आसपालासपद्यर्घ्यं चन्द्रकं समर्पयामि। पञ्चामृतेन स्नापयामि। शुद्धोदकेन वरुणाय नमः। गङ्गाद्या सरितमुपागच्छत गङ्गे च यमुने गोदावरी सरस्वती नर्मदे सिन्धु कावेरी जलेस्मिन् सन्निधिं कुरुक्षेत्रे गया गङ्गा प्रभासे पुष्कराणि च एतानि पुण्यतीर्थानि श्री भगवत दधिवामदि पार्श्वविभागे महास्नान संकल्पकाले भवन्ति। ॐ विष्णोर्विष्णोर्विष्णुः शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। स्मृते सकलकल्याणं यत्रयायते गुरुत्तमसमजयं प्रियामि शरणं सङ्गतकवलापाय द्वारिकाच्युत गोविन्द पुण्डरीकाक्ष रक्ष मां शरणागतः। ॐ विष्णोर्विष्णोर्विष्णुः श्रीमद्भगवत महापुरुषस्य विष्णुराज्ञया प्रवर्तमानस्य अद्यस्य ब्रह्मणनित्ये प्रारम्भे एकपञ्चाशत्तमे वर्षे प्रथममासे प्रथमपक्षे प्रथमदिवसे अन्नस्तृतीयामे तृतीयमुहूर्ते प्रथन्त्यादिद्वात्रिंशत्कल्पामध्ये अष्टमे श्री श्वेतवारतत्त्वे स्वायम्भुवादिमन्वन्तरामध्ये सप्तमे वयोसवमन्वन्तरे कृताकृताद्वाप्रकल्संज्ञकानां चतुर्णां युगानामध्ये वर्तमाने अष्टाविंशत्तमे कलियुगे परिप्रथमपादे भारतवर्षे भरतखण्डे जम्बूद्वीपे आर्यमूर्तिदेशान्तर्गते पुण्योत्सव।